मधुरं मधुराक्षरम् आरुह्य कविताशाखां वन्दे वाल्मीकिकोकिलम्। श्रीमान् वेङ्कटनाथार्यः कवितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सदा हृदि। श्री गुरुभ्यो नमः। वन्दे संस्कृतमातरं सर्वेभ्यः नमांसि। पठामः, गद्यं पठामः। अहं चिन्तयामि सर्वे मया सह पठन्ति इति। प्रायः तदनन्तरं पृच्छामि पठन्ति वा इति ज्ञायते। श्रीरघुवीरगद्यं जयत्याश्रितसन्त्रासध्वान्तविध्वंसनोदयः प्रभावान् सीतया देव्या परमव्योमभास्करः। जय जय महावीर महाधीर धौरेय देवासुरसमरसमय समुदित निखिल निर्जर निर्धारित निरवधिक माहात्म्य दशवदन दमित दैवत परिषदभ्यर्थित दाशरथि भाव दिनकर कुल कमल दिवाकर दिविशदधिपतिरण सहचरण चतुर दशरथ चरमरुण विमोचन कोसल सुता कुमार भाव कंचुकित कारणाकार कौमार केलि गोपायित कौशिकाध्वर रणाध्वर धुर्य भव्य दिव्यास्त्र बृंदवंदित प्रणत जन विमत विमथन दुर्ललित दोर्ललित तनुतर विशिख विताडन विघटित विशरारु शरारु ताटका ताटकेय जड किरण शकल धर जटिल नटपति मकुट तट नटन पटु विबुध सरिदति बहुल मधुगलन ललित पद नलिन रज उपमृदित निज वृजिन जहदुपल तनु रुचिर परम मुनिवर युवति नुत कुशिक सुत कथित विदित नव विविध कथा मैथिल नगर सुलोचनालोचन चकोर चंद्र खंड परशुको दंड प्रकांड खंडन शौंड भुजदंड चंडकर किरण मंडल बोधित पुंडरीक वन रुचि लुंटाकलोचन मोचित जनक हृदय शंकातंक परिहृत निखिल नरपति वरण जनक दुहितृकुच तट विहरण समुचित करतल शतकोटि शतगुण कठिन परशुधर मुनिवर कर धृत दुरवनमतम निज धनुराकर्षण प्रकाशित पारमेष्ट्य क्रतुहर शिखरि कंदुक विहृत्युन्मुख जगदरुन्तुदजित हरिदन्ति दन्त दन्तुरोरोन्त दशवदन दमन कुशल दश शत भुज मुख नृपति कुल रुधिर झर भर भरित पृथुतर तटाक तर्पित पितृक भृगुपति सुगति विहति करनत परुडिषु परिघ अनृत भय मुषित हृदय पितृवचन पालन प्रतिज्ञावज्ञात यौवराज्य निषाद राज सौहृद सूचित सौशील्य सागर भरद्वाज शासन परिगृहीत विचित्र चित्रकूट गिरि कटक तट रम्यावसथा अनन्य शासनीय प्रणत भरत मकुट तट सुघटित पादुकाग्र्याभिषेक निर्वर्तित सर्वलोक योगक्षेम विशित रुचि विहित दुरित वल मथन तनय बलि भुगनुगति सरभस शयन तृण शकल परिपतन भयचकित सकल सुर मुनिवर बहुमत महास्त्र सामर्थ्य द्रुहिण हर वल मथन दुरालक्ष्य शरलक्ष्य
दण्डका तपोवन जंगम पारिजात विराध हरिण शार्दूल विलुलित बहुफल मख कलमरजनिचर मृग मृगयारंभ संभृत चीर भृदनुरोध त्रिशिरशिरस्त्रितयतिमिर निरासवासरकर दूषण जलनिधि शोषण तोषितर्षिगण घोषित विजय घोषण खरतर खरतरु खंडन चंड पवन विसप्त रक्षः सहस्र नलवन विलोलन महाकलभ असहाय शूर अनपाय साहस महित महामृध दर्शन मुदित मैथिली दृढ़तर परिरंभण विभव विरोपित विकट वीरव्रण मारीच माया मृग चर्म परिकर्मित निर्भर दर्भास्तरण विक्रम यशोलाभ विक्रीत जीवित गृध्रराज देहदिधक्षालक्षित भक्तजन दाक्षिण्य कल्पित विबुध भावक बंधाभिनंदित अवंध्य महिम मुनिजन भजन मुषित हृदय कलुष शबरी मोक्ष साक्षी भूत प्रभंजन तनय भावुक भाषित रंजित हृदय तरणि सुत शरणागति परतंत्रीकृत स्वातंत्र्य दृढ़घटित कैलास कोटि विकट दुंदुभि कंकालकूट दूर विक्षेप दक्ष दक्षिणेतर पादांगुष्ठधर चलन विश्वस्त सुहृदाशय अति पृथुल बहुविटपि गिरिधरणि विवर युगपदुदय विवृत चित्र पुंख वैचित्र्य विपुल भुज शैल मूल निबिड़ निपीडित रावण रण रणक जनक चतुरुधि विहरण चतुर कपि कुलपति हृदय विशाल शिलातल दारण दारुण शिलीमुख अपार पारावार परिखा परिवृत परपुर परिसृत दवदहन जवन पवन भव कपिवर परिष्वंग भावित सर्वस्वदान अहित सहोदर रक्षः परिग्रह विसंवादि विविध सचिव विप्रलंभ समय संरंभ समुजृंभित सर्वेश्वर भाव सकृत् प्रपन्न जन संरक्षण दीक्षित वीर सत्यव्रत अद्यारभ्य युद्धकाण्डस्य विषये वयं पश्यामः। युद्धकाण्डः रामायणे महान् दीर्घः काण्डः। अत्र 28,100 सर्गाः सन्ति। अत्र रघुवीरगद्ये 31 चूर्णिकासु अत्र युद्धकाण्डस्य वर्णनं कृतमस्ति वेदान्तदेशिकैः। प्रथमं साक्षात् चूर्णिकामेव पश्यामः। तत् पूर्वं किञ्चित् युद्धकाण्डस्य समग्रकथाम् अहं न वदामि, यतः सुदीर्घः अस्ति। अतः मध्ये मध्ये यदा चूर्णिकायाः पूर्वम् अथवा मध्ये यद् विवरणम् अपेक्षितं तदा तस्य विषये वदामि। यतः युद्धं प्रधानतया अत्र राम-रावणयोः युद्धं। संस्कृतभाषायाम् अलङ्काराः इति सन्ति काव्ये। यथा वयं देहस्य अलङ्कारं कुर्मः तथा काव्यपुरुषस्य अथवा काव्यकन्निकायाः अपि अलङ्कारः क्रियते कविभिः। तत्र सामान्यतया उपमा, रूपक, उत्प्रेक्षा, अतिशयोक्ति, श्लेष एतत् सर्वं सुपरिचितमेव। एवमेव अनन्वय इति अलङ्कारः अस्ति। तत्र प्रसिद्ध उदाहरणं राम-रावणयोः विषये एव अस्ति। गगनं गगनाकारं
सागरं सागरोपमं राम रावणयोर्युद्धं राम रावणयोरिव इति। सामान्यतया यः साहित्यविद्यार्थी अनन्वयालङ्कारविषये पठति एतदेव उदाहरणम्, अन्यत् प्रायः एकं वा द्वयं वा भवेत्। एतद् अनन्वयः, अन्वयः नास्ति इति। उपमानोपमेयत्वं यदा एकस्य एव वस्तुनः तदा अनन्वयः इति लक्षणम्। उपमान is that which is to which it is compared. Upameya is the thing that we are going to describe. उपमान उपमेयत्वं यदा एकस्य एव वस्तुनः वयम् एतस्य वर्णनं कर्तुम् इच्छामः अमुकस्य, for example, we want to describe राम रावण युद्धः, किन्तु तस्य उपमानं केन सह कल्पयामः? तस्य तत् कल्पनां कर्तुमपि अन्यत् किमपि न लभ्यते तादृशप्रसङ्गे। तादृशप्रसङ्गे इत्युक्ते कविना तद् अद्वितीयं, तस्य समानं किमपि नास्ति, असदृशम् इति यदा वक्तुम् इच्छति तदा अनन्वयालङ्कारस्य वर्णनं भवति। इदानीं गगनस्य आकाशस्य वर्णनं कुर्मः इति कोऽपि प्रयत्नं करोति चेत् तत् कथं कर्तुं शक्यते वा? गगनं कथम् अस्ति? अन्येन केन सह गगनस्य वर्णनं कर्तुं शक्नुमः? गगनं गगनाकारम्, आकाशः कथम् अस्ति? आकाश इव अस्ति। सागरं कथम् अस्ति? सागरं सागरोपमम्। सागरम् अतीव सागरस्य विस्तारः, वैशाल्यं यथा अस्ति, अस्माकं दृष्टेः सीमा भवति, किन्तु सागरस्य न, तावत् दूरे तस्य दृश्यं भवति। अतः सागरं सागरोपमं। सागरः कथम् अस्ति इत्युक्ते सागरवत् अस्ति। एवमेव राम रावणयोः युद्धं तत् कीदृशं घोरं युद्धं सञ्जातं। 7 दिनानि, सत्यं सप्ताहपर्यन्तं राम रावणयोर्युद्धं। त्रेतायुगे 7 दिनानि इत्युक्ते कलियुगे कति दिनानि इति अहं न जाने, किन्तु अति दीर्घतमं युद्धं राम रावणयोः भवति। तत् कथम् आसीत् इति कविः वदति। राम रावणयोरिव, तस्य पुनः अन्येन सह तत् तुलनाम् अथवा सादृश्यं कल्पयितुं न शक्यते वा, तथा आसीत्। अतः युद्धकाण्डः अति दीर्घः अस्ति। विषयदृष्ट्या, वैशाल्यदृष्ट्या, वर्णनादृष्ट्या अत्र बहु वर्णनाः भवन्ति। अतः केवलम् केवलं पञ्चचूर्णिकायाः यत्र सम्बन्धः अस्ति तथा कथाम् उक्त्वा अनन्तरं मध्ये मध्ये चूर्णिकां पठामः, तथा कुर्मः। प्रधानतया पूर्वं किं भवति, सुन्दरकाण्डे हनुमता यत् अत्युत्तमकार्यम्, अति सन्तोषकरं कार्यं कृतं, तेन इदानीं रामस्यापि उत्साहः वर्धितः अस्ति। सः सर्वस्वं दत्तवान्, हनुमन्तम् आलिङ्ग्य। इदानीं कार्यप्रवृत्ताः भवेयुः ते सर्वे, अतः समालोचनं कुर्वन्ति। अनन्तरं तत्पूर्वं श्रीरामः पृच्छति, यतः आक्रमणात् पूर्वं सः इदानीं वनवासे अस्ति, किन्तु सः एकः क्षत्रियः राजा। महाराजेन के विषयाः ज्ञातव्याः भवन्ति तत्सर्वं सः जानाति, राजनीतिं सः जानाति। अतः शत्रोः आक्रमणात् पूर्वं तस्य नगरस्य, इदानीं विदेशः सः, एतेषां तत् कुत्र, लङ्कानगरी कुत्र अस्ति, कथमस्ति, कल्पनापि नास्ति। अतः विस्तरेण वक्तुं हनुमन्तं प्रार्थयति रामः। अनन्तरं हनुमान् सर्वं वदति, तत्र दुर्गाः, रक्षणाव्यवस्था, सः अत्यन्त वाक्पटुः, सः समस्तं तत्र दृष्ट्वा आगतवान्।
तत्र जनानां स्वभावं ज्ञातवान् सः। लङ्कानगर्याः दुर्गव्यवस्था, रक्षणाव्यवस्था, राक्षसाः कथं सन्ति, समस्त he gives an aerial view of Lanka, a very beautiful description of course, तद् ददाति। तदनुगुणम् इदानीं प्रथमकार्यं किं? समुद्रतरणमेव प्रथमकार्यं। यतः लङ्का समस्त दिग्भिः समुद्रैः आवृतः अस्ति, अतः प्रथमं समुद्रं तीर्त्वा एव तद् तस्मिन् तीरे लङ्कानगरी अस्ति। तत्र पर्वतः अस्ति, तत् पुनः अरण्यानि सन्ति, मध्ये त्रिकूटाचलः, त्रिकूटाचलस्य उपरि लङ्कानगरी निर्मिता अस्ति। अतः तावत् पर्यन्तम् एतैः गत्वा अनन्तरमेव युद्धं भवति खलु। अतः प्रथमं तरणार्थं सिद्धता। अतः सर्वे समुद्रतीरे, भारतस्य दक्षिणतीरे ते सर्वे सपरिवारं सर्वे वानराः, कोटिसङ्ख्याकाः वानराः, सुग्रीवः, अङ्गदः, हनुमान्, जाम्बवान्, अनन्तरं रामलक्ष्मणौ सर्वे तत्र सन्ति। अत्र किं भवति, लङ्कायां लङ्कादहनं कृत्वा हनुमान् तु ततः गतवान्, अत्र रामसमीपे आगतवान् अस्ति, किन्तु तस्य परिणामः महान् सञ्जातः लङ्कापुर्याम्। अतः रावणस्य मनसि अपि इदानीम् एषः तु आगत्य गतवान्, एषः सः दूतवधम् इच्छति, किन्तु विभीषणः मध्ये प्रविश्य दूतवधः शास्त्रनिषिद्धः इति वदति। अतः दूतं केवलं किञ्चित् हानिं कृत्वा पुनः प्रेषयन्ति, किन्तु रावणः जानाति, सः गत्वा सर्वम् अत्रत्य वृत्तान्तं सर्वं तत्र निवेदयति इति जानाति। अतः एतैः अपि लङ्कायामपि युद्धसिद्धताः भवन्ति। प्रथमं सः सर्वान् समन्त्रालोचनं करोति, रावणः अपि, प्रहस्त, विभीषण, सर्वे मन्त्रिणः तत्र सन्ति। अनन्तरम् एषः युद्ध सेनाविषये सर्वम् एतत् चिन्तनं करोति, तेषाम् अभिप्रायं पृच्छति। अनन्तरं विभीषणः रावणस्य कार्यं सः योग्यम् इति न चिन्तयति, रावणम् उद्दिश्य सः उपदिशति, एतद् कुकार्यं कृतं भवता, त्वया सीतां रामाय प्रत्यर्पय इति एवं वदति। यतः इदानीमेव बहु नष्टम् आपतितं लङ्कायाः उपरि, बहवः मुग्धजनाः अपि कारणं विना तेषामपि जीवहानिः, सम्पद्धन कनक सर्वं बहु अभवत्। अतः एतद् मास्तु, सीतां प्रत्यर्पय रामाय, रामः सामान्यः न इति वदति। किन्तु रावणः अतीव क्रुद्धः भवति, एषः पुनः पुनः तदेव वदति। अनन्तरं रावणः, भवान् अत्र लङ्कायां स्थातुम् अनर्हः इति बहिष्कारम्, इत्युक्ते he banished विभीषण फ्रम् लङ्का। विभीषणः तस्य अन्यमित्रैः सह समुद्रतीरम् आगच्छति, सः अन्तरिक्षः एव, they have all those powers, he doesn't land, तस्य यानमेकम् अस्ति, सः तत्रैव स्थित्वा प्रार्थयति, अहं शरणागतः अत्र रामं द्रष्टुम् आगतः अस्मि इति। तद्दृष्ट्वा अत्र वानरसैन्ये अथवा अस्मिन् सुग्रीव रामलक्ष्मण सर्वे सम्मिलिताः, अत्र बहुविध चर्चाः, प्रश्नाः, संशयाः, भीतिः, सर्वे विविध विषयकाः सम्भवन्ति। यतः विभीषणः कः? शत्रोः रावणस्य अनुजः, सः अस्मिन् समये आगतः अस्ति, शरणागतः अस्ति इत्युक्ते तद् विश्वासं कर्तुं शक्यते वा? सामान्यैः अस्माभिः तु न शक्यते, यतः शत्रोः साक्षात् अनुजः एषः।
इदानीं कथं विश्वासं कुर्मः? एवम् अतः अत्र विविध विचाराः उद्भवन्ति, तत् पश्यामः किमिति। अत्र प्रथमम् अर्थं वदामि, अनन्तरं मध्ये किञ्चित्। अहितः, अहितः इत्युक्ते हितः वा रावणः? न हितः इत्युक्ते सः शत्रुः, विपक्षीयः, विपक्षीयशत्रोः सहोदरः। सहोदरः कः? अनुजः विभीषणः। सः एव रक्षः, सः अपि राक्षसः। अहितसहोदररक्षः इति विभीषणस्य, विभीषण इति नाम नास्ति, किन्तु सः तस्य आगमनेन एव सः राक्षसराजस्य रावणस्य भ्राता इति अत्र ध्वन्यते। अहितसहोदररक्षः शत्रुपक्षस्य रावणस्य अनुजस्य विभीषण इति राक्षसस्य परिग्रह। परिग्रह इत्युक्ते स्वीकार, परिग्रहविषये, स्वीकारविषये विसंवादी। विसंवाद इत्युक्ते विविध संवादाः, भिन्न भिन्न संवादाः विरोधं प्रकटयन्ति, वेरैटीस् आफ् कान्वर्सेशन्स्। विसंवादी, विसंवादिनाम् इति तत्र विभक्तिम् इच्छन्ति चेत् अहितसहोदरस्य, शत्रुपक्षस्य रावणस्य रक्षः, राक्षसभूतस्य विभीषणस्य परिग्रहविषये, स्वीकारविषये विसंवादिनां, विविधप्रकारस्य चर्चां कुर्वतां विविधसचिव विप्रलम्भ। विविधसचिव तत्र अनेक प्रकाराणां वानराः आसन्। जाम्बवान् सः आसीत्, लक्ष्मणः आसीत्, हनुमान् आसीत्, अन्ये बहवः, मैन्दः, नल, नील प्रमुखाः एव बहु आसन्। सुग्रीवस्य सचिवाः ते सर्वे। विविधसचिव विप्रलम्भ। विप्रलम्भ इत्युक्ते तस्य विप्रयोगः अथवा भिन्नाभिप्रायः। तेषां लोको भिन्नरुचिः इति अस्ति उक्तिः। एवम् अहम् एतद् योग्यमिति चिन्तयामि, अन्यस्य तद् न उचितम् इति एवं भावना भवति। एवं तत्रापि विविधसचिव विप्रलम्बः, विविधसचिवानां मन्त्रिणां विप्रलम्बः, भिन्नाभिप्रायः। विप्रलम्भे भिन्नाभिप्राये, विप्रलम्भसमये, भिन्नाभिप्रायसमये एवं महान् कोलाहलः सञ्जातः तत्र शिबिरे। संरम्भ, अत्यन्त संभ्रमः। संभ्रमः इत्युक्ते अर्थद्वयम् अस्ति। एकं तु यदा उत्सवः भवति तदा महान् संभ्रमः भवति। तत्र किं भवति, यदा वयम् अत्यन्त उद्वेगम् अनुभवामः, अस्माकं चलनवलनं सर्वं शीघ्रं शीघ्रं भवति, अथवा ध्वनिः अपि उच्चैः भवति। एवं तत्र महान् कोलाहलः सञ्जातः वानरशिबिरे। विविधसचिव विप्रलम्भसमये संभ्रमेण समुजृम्बित। तस्मिन् समये समुजृम्बित इत्युक्ते प्रकटित, एक्सिबिटेड्, सर्वेश्वर भाव, सर्वशक्तित्वं यः प्रकटितवान्, हे राम जय जय। अत्र किञ्चित् अत्र पश्यामः कथम् अस्ति इति। सर्वे अत्यन्त सन्तुष्टाः सन्ति, तथैव इदानीं कार्यप्रवृत्ताः भवन्ति। समुद्रतीरे सर्वे आगच्छन्ति। विभीषणः तत्र आगच्छति। सः किं करोति, तत्र एकम् अपन्थानं तु गच्छन्तं सोदरोऽपि विमुञ्चति इति अस्ति। विभीषणः किं कृतवान्,
भ्रातरं त्यक्त्वा यतः सः सन्मार्गे नासीत्, दुष्टमार्गे आसीत्, अतः तं त्यक्त्वा सः अत्र रामस्य समीपम् आगच्छति। केवलं न आगच्छति, त्वमेव शरणमिति शरणागतः प्रपन्नः शरणागतः आगच्छति, रक्षणं प्रार्थ्य आगच्छति। तदा किं भवति, सः अन्तरिक्षे एव स्थित्वा स्वस्य विषयम् उक्त्वा सः वदति, अहं पुत्रान् दारांश्च त्यक्त्वा राघवं शरणं गतः, सर्वलोकशरण्याय राघवाय महात्मने क्षिप्रं विभीषणम् उपस्थितम् इति प्रार्थयति। अहं रावणानुजः उपस्थितः इति। एतत् श्रुत्वा अत्र प्रथमं कारणं तु एषः शत्रुपक्षीयः। राक्षसानां विषये हनुमत् मुखात् ते बहुधा श्रुतवन्तः। ते मायाविनः, अत्यन्तपराक्रमिणः, क्रूरिणः। तदेव पराक्रमः अस्ति चेत् चिन्ता नास्ति, किन्तु दया किञ्चिदपि नास्ति। कामरूपिणः तथा अत्यन्तक्रूरिणः, एवं सर्वं सर्वे श्रुतवन्तः। अतः इदानीम् एकैकः शत्रुपक्षीयः यदा आगच्छन्ति, सुग्रीवः अपि राजा अस्ति, सः अपि राजनीतिं जानाति। सः वदति, एषः विभीषणः सामान्य राक्षसः न, सः साक्षात् रावणस्य अनुजः। अनन्तरं यदि अस्मिन् समये इत्युक्ते कदा इति, इदानीं लङ्कादहनम् अभवत्, हनुमान् लङ्कायां भीतिम् उत्पाद्य आगतवान् अस्ति। अस्मिन् इत्युक्ते लङ्कायाः सङ्कटसमयः। अस्मिन् समये स्वस्य सहोदरं त्यक्त्वा विभीषणः अत्र आगतवान् अस्ति। एतस्य परिग्रहः स्वीकारः सर्वथा योग्यः न, यतः यः भ्रातरम् एव त्यक्त्वा, तदपि कष्टकरसमये त्यक्त्वा आगतवान् अस्ति, एतस्मिन् अस्माकं विश्वासः कथं भवेत्? एषः अस्मान् अपि एवमेव त्यक्त्वा अन्यत् किमपि कुकार्यं कुर्यात् इति सुग्रीवस्य अभिप्रायः। अनन्तरम् अन्यः वदति, तत् किमर्थं कालस्य व्यर्थहरणं, साक्षात् अस्य चित्रवधं कुर्मः। सः किञ्चित् बहु केचन समाधानेन वदन्ति, केचन उग्र मनसि प्रथममेव ते विवेकशून्याः इत्युक्ते प्रथमं क्रोधः अथवा झटिति हिताहितम् अविचार्य केचन वदन्ति। तादृशः एकः वदति, न किमपि मास्तु, सः आगतवान् अस्ति, तं गृहीत्वा तस्य वधं कुर्मः इति एकः वदति। अनन्तरम् अन्यः वदति, एषः कोऽपि मायावी स्यात् अथवा साक्षात् रावणः एव, एवं सः कामरूपी खलु, यत्किमपि पूर्वं भिक्षुरूपेण आगत्य सीताम् अपहृतवान्, इदानीमपि स एव तस्य अनुजस्य रूपेण, यतः हनुमान् दृष्टवान् अस्ति विभीषणं, सः यद्यपि रावणस्य अनुजः तथा नास्ति इति अपि वार्ता श्रुता। प्रायः किमपि कुतन्त्रं मनसि कल्पयित्वा अत्र आगतवान् स्यात् इति अन्यः वदति। अनन्तरं एषः जाम्बवान् वदति, स्वामी परित्यागं कृत्वा सः आगतवान् अस्ति। महाभारतेऽपि पश्यामः, कर्ण-दुर्योधनयोः विषये यदा पश्यामः, अत्यन्त स्नेहस्य, मैत्री स्वभावस्य उत्तम उदाहरणं भवितुम् अर्हति कर्णः, किन्तु सः कस्य एतत् सहायं कृतवान्? अधर्मस्य। तेन कारणेन तस्य तादृशी प्रशंसा न भवति। अतः स्वामी यथा कथञ्चित् भवतु, तदाश्रितैः तस्य
अनुमोदनम् अथवा तस्य विरुद्धं किमपि न आचरणीयम् इति एकः पक्षः। अतः स्वामी परित्यागं कृत्वा आगतवान् अस्ति, अतः न स्वीकारार्हः इति जाम्बवान् वदति। श्रीरामः हनुमन्तं पृच्छति। हनुमान् वदति, यथा मया दृष्टं लङ्कायां विभीषणः तथा नास्ति, अतः किमपि अविचार्य किमपि करणं न उचितं। यदि सः शरणागतः आगतवान् अस्ति तर्हि तत्र कारणम् अस्ति किमपि। सः निश्चयेन रावणात् भीतः, रावणात् बहिष्कृतः शरणम् आगतः अस्ति। एतत् सर्वम् उक्त्वा सः किं करोति? अतीव बुद्धिमान्। मम अभिप्रायः एषः, त्वं यथा इच्छसि तथा कुरु, अन्तिमनिर्णयः भवतः एव, तव एव इति वदति। एवं परस्परचर्चाः, तदेव कदाचित् ध्वनिः उच्चैः भवति, एकस्य अभिप्रायम् अन्यः विरोधं करोति, स एव महान् युद्धवत् भवति, वाग्युद्धं भवति। तादृशसमये रामः किं करोति? सर्वे समुजृम्बित सर्वेश्वरभाव इत्युक्ते नायकः कीदृशः भवेत्? एवमेव यदा कुत्रचित् भवति, एकेन तु निर्णयः स्वीकरणीयः एव, नो चेत् एवमेव कदाचित् वयमपि अस्माकं शासकभवने पश्यामः, केवलं सर्वे उच्चस्वरेण स्व अभिप्रायम्, एकस्य अन्यः न शृणोति, तथैव भवति। किन्तु तादृश परिस्थितौ, तादृशसमये नायकेन ईश्वरभाव, सर्वेश्वरभाव, सः तादृशं निर्धारं स्वीकृतवान्। स्वीकृत्य तस्य अनुमोदनमपि करोति, तथैव तस्य सार्थक्यमपि वयम् अनन्तरं पश्यामः। तादृशविश्वासः रामस्य विभीषणे आसीत्। अतः सः वदति, न एषः शरणागतः आगतः अस्ति, शरणागतस्य रक्षणं मम कर्तव्यम्। यः अभयं सम्प्रार्थ्य आगच्छति तस्य रक्षणं, पूर्वमपि वयं दण्डकारण्ये ऋषयः शरणमागताः, पूर्वं तद्दिने उक्तवती, सीतां वदति, यः अभयं सम्प्रार्थ्य आगच्छति तस्य ददामि एव, तद् मम व्रतम् इति वदति। तथा एषः सर्वे समुजृम्बित सर्वेश्वरभावः, स्वस्य विभीषणस्य स्वीकारविषये दृढनिर्धारं प्रकटीकृत्य स्वस्य नायकत्वं यः विजृम्भितवान्। हे राम, जय जय। Victory to you, O Lord Rama. You took an independent decision in giving protection to Vibhishana. Here, that independent decision, he listens to everybody. He doesn't take any decision alone. Without listening to them, he doesn't take. He decides, thinks about the merits and demerits of the situation, and then he takes this decision. So decision in giving protection to Vibhishana, the brother of your enemy, without worrying about the risks involved, without worrying it. अत्रापि कदाचित् भाषा प्रयोगे किं भवति? वितौट् वरिङ्ग् इत्युक्ते राजा भूत्वा किम् एषः किमपि अविचार्य एवं निर्धारं स्वीकरोति वा इति अस्माकं मनसि भवति। तथा न, वितौट् वरिङ्ग् इत्युक्ते एषः अग्रे यद् भविष्यति तत् सोढुं शक्तः अस्ति रामः। तद् अग्रे यद् भविष्यति तस्य परिणाममपि स्व शौर्येण, स्वपराक्रमेण तस्य अभिमुखं कर्तुं सः समर्थः अस्ति। Thus proclaiming your lordship. एकेन निर्धारः स्वीकरणीयः एव, नो चेत् पुनः अग्रे कार्यम् एव, तत्रैव कार्यं स्थगितं भवति। तस्मिन् समये एवं कृतवान् राम। हे राम, त्वम् एवं कृतवान्, जय जय।
तस्य कारणं किमर्थं? सः किमर्थं विभीषणस्य अभयं दत्तवान्? सकृत् प्रपन्नजन संरक्षण दीक्षिता। एतत् तस्य पुनः विशेषणं टाइटल। कीदृश दीक्षिता सः? सकृत् प्रपन्नजन संरक्षण दीक्षिता। सकृत् इत्युक्ते एकवारं, यः एकवारं वा अहं शरणागतः अस्मि इति वदति, सकृत् इत्युक्ते वन्स्। सकृत् एकवारं, प्रपन्नजनः शरणागत। जन इति शब्देन, जन इति पदेन अत्र न केवलं मनुष्यः, प्राणी, यत् जन्तुमात्रं, यद्यपि जीवी, यद्जीवी अस्ति प्रपन्नः अस्ति चेत् संरक्षण दीक्षिता, तेषां संरक्षणे परिपालने दीक्षितः एषः दृढव्रतः। You have taken a vow to protect anyone who surrenders unto you. तत्र रामः किं करोति? केवलं साक्षात् स्वनिर्धारं न श्रावयति। पूर्वं तत्र कपोतकथां प्रायः भवन्तः जानन्ति। एकः व्याधः कपोतं सः तस्य कार्यमेव तत् कपोतं गृहीत्वा सः स्वगृहं प्रति गच्छन् आसीत्। महती वृष्टिः आरब्धा। तत्र कपोती तस्य पत्नी अपि उपरि आसीत्। सः व्याधस्य हस्ते पतिं पश्यति। शैत्यम् अधिकम् अस्ति। तदा किमपि तत्रैव काष्ठैः सः अग्निम् उत्पादयति। सः अतीव श्रान्तः अपि अस्ति। तत् कथायाम् अतिथिसत्कारस्य अथवा आर्तस्य रक्षणं करणीयम् इति सा कपोती तत्र अग्नौ प्रविश्य तस्य किञ्चित् आहार कथां मध्ये किञ्चित् विस्मृतवती। किम् आहारार्थं सा अग्नौ पतति वा, एतां कथां वदति रामः। एवं तादृशः कपोतः अपि शरणागतस्य रक्षणं करोति। मम विषये, आर्तानां विषये तथा तादृश क्षुद्रपक्षी अपि आत्मानमेव समर्पयित्वा अनन्तरं ज्ञायते सः केवलं सामान्यकपोतः न इति कथायां भवति। मद्विषये किम् इति, अतः सः वदति सकृत् यः शरणागतः अस्ति तस्य रक्षणम् अहं करोमि एव। जनः, तद् मनुष्यः वा भवतु, प्राणिमात्रं वा भवतु, शरणागतेः सर्वेषाम् अधिकारः अस्ति। दीक्षिता, दीक्षा इत्युक्ते किं कुर्मः? किमपि व्रतकरणात् पूर्वं कङ्कणबद्धाः भवामः। एषः कीदृशं कङ्कणं बद्धवान्? सकृत् प्रपन्नजनानां संरक्षणम् एव तस्य व्रतं। So Rama has worn kankana, and usually a thread will be worn to mark the. And that means he has been, he has made up his mind to protect the surrendered one. So that is his mission. That shows how that he strictly adheres to his opinion. तथा अतः सकृत् प्रपन्न जन संरक्षण दीक्षिता राम जय जय। वीर, अत्र केवलं वीर इति महावीर इति आसीत्। अत्र वीर इति शब्दस्य पूर्वस्यां चूर्णिकायां सकृत् प्रपन्न जन संरक्षण दीक्षिता इति अस्ति। तस्य सम्पूरणे तस्य वीर्यम् अत्यन्त आवश्यकम्। नो चेत् वयं सामान्याः किं कुर्मः? कमपि रक्षाम इति वचनं दत्वा अनन्तरं विस्मरामः। तत् लोके बहुधा वयं दृष्टवन्तः। प्राण जाये पर वचन न जाये, एतदेव रामोद्विर्नाभिभाषते।
once Rama gives his word, he never goes back. This is a very, very, that accountability is, whether it is Ramayana or Mahabharata or this Kali Yuga, this plays a lot of significance in each, on all our, in all our lives. So here tasya वीर्यम् अथवा वीरत्व स्वभावः किमर्थम् इत्युक्ते सः किं करोति समुद्रतीरे एव तद्दिनेव विभीषणं लङ्काधिपतिः इति घोषणां कृत्वा लक्ष्मणं वदति लक्ष्मण गच्छ जलमानय अत्रैव एतस्य अभिषेकः भवतु इति. This may appear a bit debatable or a bit what is this? He has not even gone to Lanka. How can he coronate Vibhishana on the banks of the ocean? The doubts may arise in our mind. But this happens with people like us, not with Rama. So once he has decided, he is so confident that he will definitely do that. सः अन्यदेकं वदति while accepting Vibhishana's surrender, आनयेनं हरिश्रेष्ठ दत्तमस्याभयं मया विभीषणो वा सुग्रीवो यदि वा रावणः स्वयम् इति वदति. एषः विभीषणः वा भवतु तदा वदति खलु अन्यः कपिः प्रायः रावणः एव मायारूपेण सः आगतवान् अस्ति इति. सः वदति एषः रावणः वा विभीषणः वा भवतु सुग्रीवः अपि पूर्वं शरणागतः तद् न वदति रावणः सुग्रीवं न स्मारयति. Even you had come to me like this. He is a very, very gentleman, Rama. He speaks only whatever is required and more of actions. So atra सः यदि रावणः स्वयं मम समीपम् अभयं सम्प्रार्थ्य आगच्छति तदा अहं रावणाय अपि अभयं ददामि एव एतत् मम व्रतम् इति तदा वदति. अतः अत्र like Veera, Rama is clever and a successful winner in such a challenge. तद् अत्यन्त विशेष गुणः तस्य. समुद्रतीरे एव विभीषणस्य लङ्काराज्याधिप इति तेन अभिषेकः कृतः. अनन्तरं तस्य निर्वहणमपि करोति. अतः तत्र वीर इति सम्बोधनमस्ति. अनन्तरं सत्यव्रता, सत्यमेव एतस्य व्रत तदेव उक्तवती. यः सत्यात् कदाचित् परान्मुखः न भवति. एकवारं सत्यम् इत्युक्ते यथार्थम्, अस्खलितं नेवर् टु अपहोल्ड् ट्रूत्. पेनेन्स् इस् वाट्, तेन विमुखः न भवति. स एव नियमः, तादृशमेव. Just these two adjectives, though they appear simple, to practice those two qualities. One is Veera, keeping up, seeing the consequences and being very courageous, brave, everything put together here. To make decisions, all of us are able, we can make, capable, but to keep up, one should have physical strength as well as mental strength. द्वयोः अपि आवश्यकता अस्ति. तादृशः रामः. अनन्तरं सत्यव्रता, having promised him, he keeps up his word. Like विभीषणस्य लङ्काधिपति पदवीमपि ददाति. तदर्थं स्वस्य प्राणान् न परिगणय्य, प्राणान् न गणयित्वापि तत् कर्तुं सः सिद्धः अस्ति. अतः वीर सत्यव्रत द्वयमपि विभीषण शरणागति विषये तस्य गुणः यः अस्ति तस्य वर्णनं भवति.
अनन्तरम् अस्तु, एतत्तु प्रासङ्गिकं। विभीषणशरणागतिः किं मध्ये तत् अग्रे कार्यं करणीयम् आसीत्, सेतुबन्धः करणीयः आसीत्। तस्मिन् समये विभीषणः तत्र आगच्छति and a very beautiful चूर्णिका अत्र प्रतिशयन भूमिका भूषित पयोधि पुलिन। प्रतिशयनम् इत्युक्ते तत्र किञ्चित् lying down, reclining in front of, like facing the ocean, प्रतिशयनम् अथवा उपवेशनम् अपि भवति। उपवेशनम् इत्युक्ते साक्षात् समुद्रतीरे उपवेशनं न, किञ्चित् शयनरूपेण एव प्रतिशयन शयनं तस्य भूमिका भूषित। प्रतिशयन भूमिका इत्युक्ते शय्यासने यः शय्यासने वेषं धृत्वा, भूमिका इत्युक्ते तथा यथा इदानीं रङ्गनाथः अस्ति शेषशायी, तादृश वेषधरः एषः समुद्रस्य पुरतः सः तथा भूषितपयोधिपुलिन, भूषित अलङ्कृत पयोधिपुलिन, पयोधेः पुलिनं सागरस्य सैकतम् इत्युक्ते this is an adjective again. All are adjectives, each one is different and in a different way. अत्र श्रीरामस्य सौन्दर्यं कथमस्ति। इदानीं रामः 3 रात्रिपर्यन्तं समुद्रतीरे दर्भशयनः, दर्भशयनम् इति there is a place near रामेश्वरं, तिरुपुल्लाणि इति तस्य तमिळ् भाषया नाम। तत्र कथाद्वयम् अस्ति। पुल नाम मुनिः आसीत्, पुल आणि तस्य वारण्यम् इति एकः। अत्र दर्भशयन इति रामः, श्रीरामः तत्र कुशशयनः, कुश इति तृणविशेषे सः शयनं कृत्वा अथवा उपविश्य सः समुद्रराजम् उद्दिश्य 3 रात्रिपर्यन्तं तत्र मनसि सङ्कल्पं कृत्वा, मनसि एव किमपि प्रार्थयन् ध्यानं कुर्वन् तत्र उपविष्टवान् आसीत्। सो हियर् करुणासागरः, करुणासागर वर्सस् दिस् महासागर। Rama's in Ramayana, Rama's color of the body is just like Megha Shamalaha, a sort of bluish tinge. So tatra katham asti, युष्माकं नयनयोः पुरतः एकत्र समुद्रः अस्ति, समुद्रस्य वर्णः अपि नीलः। अत्र तस्य प्रतिबिम्ब इव करुणासागरः एषः अस्ति। So it is like both are complementing each other, this sagara as well as this karuna sagara. So such a beautiful, the sight itself is so beautiful. तादृश राम जय जय इति। प्रतिशयन भूमिका भूषित पयोधि पुलिन। अत्र विभीषणः सूचयति पूर्वं, तत्पूर्वं किं भवति। इदानीं सागरः अस्ति, सागरे सागरं तीर्त्वा गन्तव्यं चेत् सागरे मार्गस्य निर्माणः करणीयः। जलं सर्वत्र जलम् अस्ति, कथम् एतत् क्रियते। हनुमान् जाम्बवान् ते सर्वे किञ्चित् प्रयत्नं कुर्वन्ति, शरणागताः भवन्ति, सागरम् उद्दिश्य सम्प्रार्थयन्ति, किमपि ते विफलाः जाताः। अनन्तरं विभीषणः सूचयति श्रीरामं, सगरपुत्रैः एतत् कृतं, सागर इत्येव तस्य, अतः भवान् सागरं प्रति शरणं गच्छ। मनसि एव सः सङ्कल्पं कृत्वा अत्यन्त विनम्रः भूत्वा तत्र सागरतटे शरणागतः, शरणागतिः रामेण अनुष्ठिता। अंजलिं प्राङ्मुखः कृत्वा प्रतिशिष्ये महोदधेः। वाल्मीकि तथा वदति,
अंजलि इत्युक्ते किम्? एवं हस्तः अंजलिः परमा मुद्रा इति अस्ति। वयं नमस्ते इति यदा वदामः एवमेव एतत् कुर्मः। एतस्य अन्यत्रापि वेदान्तदेशिकैः यतिराज विंशति इति स्तोत्रगुच्छेपि भगवत् रामानुजाचार्याणाम् अंजलि मुद्रा इति अस्ति. So this is such a powerful mudra. This is like pratyastra. If somebody comes with so much of anger or like attacking this mind, full of thoughts like that, this just Anjali mudra will be like one pratyastra. It will calm down him. Tatha tatra uchyate. तादृश अंजलिबद्धः एषः तत्र करोति. So usually these things, this prayopavesha or satyagraha, this is a technique of a powerful person staking his unshaken persistence before an equally strong force. So the ocean is very powerful. Ocean shore, and this how beautiful it is. The ocean shore, the sands are so beautiful, and this blue figure of Rama, almost the in front opposite the blue ocean, is like kavehe manasi tatha asti karunasagara महासागरयोः एतत् परस्पर बिम्ब प्रतिबिम्बत्वम् इव इति. अत्र स्थगयामि. किमपि अस्ति चेत् यतः अग्रे पुनः युद्धवर्णनं तत् भवति एव. केचन वाल्मीकिरामायणस्य श्लोकान् अत्र उद्धरन्ति. Mahan Santoshaha. I know very well that many of you, maybe all of you, are very, very well read. अहं तु आत्मानं धन्यां भावयामि, यतः मम श्रोतारः सामान्याः न, सर्वे संस्कृतभाषायाम् अनन्तरं भारतीय साहित्य, संस्कृतसाहित्यविषये, व्याकरणविषये सर्वे अधीतशास्त्राः. अतः यदि अत्र चैट् मध्ये भवन्तः तद् श्लोकं वा किमपि प्रेषयन्ति, तद् विषये अहं न वदामि. न तथा न, यथार्थमेव वदन्ति अस्मि. अहं पुनः पुनः वदामि, मम कार्यमत्र वेदान्तदेशिकानां रघुवीरगद्यस्य चूर्णिकायाः यथामति एकैकस्य पदस्य अर्थम् उक्त्वा तस्य विवरणं. यदि अन्य विषयाः प्रासङ्गिकवशात् अथवा अधिकमपि न वदामि, यद् आवश्यकं तद् वदामि. अधिकं यदि वक्तुम् इच्छन्ति, अहं तु अत्र तस्य अवकाशं कल्पयामि. Anybody wants to speak? Please, I will allow you to speak. वक्तुम् इच्छति वा? See, it can be a known thing. First of all, Ramayana story everybody knows. Ramayana, if not the minor incidents, all of us roughly we know the story, and sometimes we would have listened to many upanyasas, some very सूक्ष्म घटनाः तदपि वयं प्रायः श्रुतवन्तः. If you want to share any such this thing, Kala Rajgopal भगिनी वदतु. अहं प्रसिद्धेन श्लोकमस्ति किल, सगृदेव प्रपन्नाय तवास्मीति च याचते अभयं सर्वभूतेभ्यो ददाम एतद् प्रदं मम.
सत्यम् अहं विस्मरामि एतस्मिन् समये अहं विस्मरामि चिन्ता नास्ति भवती उक्तवती खलु you told you recited that अन्यत् किमपि वक्तुम् इच्छति वा भगिनी कला भगिनी you want to tell anything else न see this sharanagati is such a powerful this thing that itself sharanagati shastram ityeva tatrapi vishishtadvaita siddhante प्रपत्ति शरणागति तस्य महान् महत्वम् अतीव अस्ति किन्तु तत्सर्वं तदेव रामायण when some great scholars give discourse each with their own perspective some take it as शरणागति शास्त्र इत्येव अभय प्रदान सारा इत्यपि वेदान्त देशिकानां ग्रन्थः अस्ति तमिळ् भाषायां everywhere the emphasis is on sharanagati how powerful it is so I do not want to discuss all that here let us take whatever is required here अस्तु अन्यः कोऽपि अस्ति वा वक्तुम् we can even do one more thing I will ask particular churnikas if anybody wants like on the spot now I will not tell today and next week you are not going to ahalya shapa vimochanasya churnikam kopi vaktum ichchati va so that whether you are reading properly or whether you that splitting is correct even that you can be or others can that shravanena eva sound is it's a form of energy यदा अन्यस्य ध्वनिं शृणुमः तदपि महान् उपयोगाय भवति so if anybody wants to chant that particular churnika you can do ahalya shapa vimochanam अथवा परशुराम गर्भभङ्गः रुक्मिणी गोपाल अस्तु भगिनी अनन्तरं गुरुमूर्ति अस्तु नमो नमः महोदय अहं श्रावयामि प्रयत्नं करोमि करोतु भगिनी धन्यवादः इदानीमेव वा आगामी वर्गे न आगामी सप्ताहे न आगामी कक्षायां न इदानीमेव अतः उक्तवती तद् मास्तु तद्दिनस्य पश्यामः आरम्भस्य न अहल्या शापविमोचनस्य चूर्णिका अस्तु कथमा चूर्णिका किं भगिनि कथमः चूर्णिका कथमः न मम स एव परीक्षां कुर्वती अस्मि भगिनि तदहं न वदामि भवत्या एव का चूर्णिका इति निश्चित्य वक्तव्यम् एषः परीक्षाकालः गुरुमूर्ति महोदय बजर राउंड कः शीघ्रं वदति पश्यामः अस्तु चित्रा गुरुमूर्ति महोदय हेलो अहं वदामि जडकिरण शकलधर जटिल नटपति मकुटतट नटनपटु विबुध सरिदति बहुल मधुगलन ललितपद नलिनरज उपमृदित निजवृजिन जहदुपल तनुरुचिर परम मुनिवर युवतिनुत उत्तमम् मधुगलन गलन तत्र लकारस्य प्रयोगः लौकिकसंस्कृते तथा नास्ति गलन न सत् दोषरहितमेव आसीत् उत्तमम् आसीत् उषा चित्रा भगिनी पृच्छामि वा परशुरामस्य गर्वभङ्गः परशुरामस्य तु अन्वेषणं कृतवती अस्मि जडकिरण न परशुराम गर्वभङ्गः ओहो बहवः सन्ति इदानीं
परशुरामस्य श्यामला वा? अहं तु अन्म्यूट् कृतवती। वदामि वा? वदतु। शतकोटि शतगुण कठिन परशुधर मुनिवर करधृत दुरवन मतम निजधरु आकर्षण प्रकाशित पारमेष्ट्य गर्वभङ्गः। गर्वभङ्गः। मुक्कै कृष्णमूर्ति वदति वा? अहं वदामि। कृतुहर शिखरि कंदु कृतुहर शिखरि जगदु रुदुत जित हरि दंति दंतु दंतु रोरंत दस वदन दगन कुशल दस शत भुज बुक नृपति कुल रुधिर जरबर भरित मृतुतर तदाक तर्पित पितृक मृगुपति सुगति विहति कर नत परुषु परिग। उत्तमम्। एवम् अस्तु, उत्तमं महोदय। एवं प्रति कक्षायां प्रश्नाः तु सामान्यतया न भवन्ति। एवं कुर्मः, अहं प्रश्नान् पृच्छामि, भवन्तः उत्तरं वदन्तु। अद्य तु अन्ये बहवः सन्ति, लता महादेवन् अस्ति, अन्यस्मिन् दिने अवकाशं कल्पयामि, अन्यथा न चिन्तयन्तु। यतः भवतामपि अभ्यासः भवति, अनन्तरं कस्याः चूर्णिकायाः कः विषयः इत्यपि ज्ञायते। अतः एतत् प्रयोगं कुर्मः किञ्चित्। केवलं 5 जनानाम् अवकाशं कल्पयितुं शक्यते, अतः नो चेत् अस्तु, समापयामः शान्तिमन्त्रेण। प्लीज अनम्यूट। कवितार्किक सिंहाय कल्याण गुणशालिने श्रीमते वेंकटेशाय वेदांत गुरवे नमः। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ओम शांति शांति शान्तिः। धन्यवादाः। शुभरात्रिः। तद्दिने एका भगिनी पृष्टवती परीक्षा विषये। एषा एव परीक्षा, दिस् इट्सेल्फ इस् द बेस्ट एग्जाम। यदि भवन्तः यदा अहं विषयं वदामि तदा झटिति चूर्णिकाम् उद्धृत्य वक्तुं समर्थाः, तद् उद्देशः सफलः। तावदेव। परीक्षा सर्वे उत्तीर्णाः भवन्ति। अत्रैव अहमपि नामानि अत्र लिखामि। ये अथवा या उक्तवती तेषां नामानि लिखामि। अहमेव वदामि पास्ड् वित् डिस्टिंक्षन् इति। अस्तु वा? अस्तु, मिलामः। मम नाम चित्रा गुरुमूर्ति, नाट् गुरुमूर्ति, चित्रा गुरुमूर्ति। अस्तु, हस्बेंड्स एड्रेस। सो अस्तु, स्मरामि भगिनी। अग्रिम कक्षा मध्ये चित्रा इत्येव आह्वयामि। धन्यवादः महोदय। अस्तु, मिलामः।